हरि ओम्। नमः सर्वेभ्यः। अद्य श्रीमद्भगवद्गीतायाः प्रथमभागस्य नवमं दिनम्। अस्तु, अग्रिमश्लोकः। ततस्वेतैर्हयैर्युक्ते महती स्यन्दने स्थितौ माधवः पाण्डवश्चैव दिव्यौ शङ्खौ प्रदध्मतुः। एकम् अस्माभिः ज्ञातव्यम्। वस्तुतः द्वादश श्लोकादारभ्य द्वादश-त्रयोदश श्लोकौ द्वौ अपि वस्तुतः कौरवपक्षस्य शङ्खनादवर्णनं भवति। प्रथमं कुरुवृद्धः आरभते, ततः परम् अन्ये सर्वे अपि तारयन्ति वाद्यानि इति ज्ञायते। ततः परं पाण्डवपक्षे पाण्डवाभ्यां तत्र शङ्खनादः क्रियते। ततः परं पाण्डवपक्षे के किं कुर्वन्ति इत्येतत् तत्र उच्यते। वस्तुतः चतुर्दशश्लोकादारभ्य तत्र पाण्डवपक्षे ये किं करिष्यन्ति, किं कृतवन्तः इत्येवं तत्र उच्यते। अतः तत्र पाण्डवपक्षस्य प्रथमः श्लोकः अयम्। अत्र पदच्छेदं पश्यामः। ततः श्वेतैः हयैः युक्ते महती स्यन्दने स्थितौ माधवः पाण्डवः च एव दिव्यौ शङ्खौ प्रदध्मतुः। अत्र पुनः हहैर् इत्यत्र पुनः विसर्गस्य रेफादेशः, पुनः हहैर्युक्ते इत्यत्रापि विसर्गादेशः भवति। पाण्डवश्चैव इत्यत्र पुनः विसर्गस्य सकारादेशे स्तुत्वम्। अत्र पुनः एकमेव क्रियापदं प्रदध्मतुः। एतत् क्रियापदं पुनः लिट्लकारस्य अत्र ध्मा धातोः लिट्लकारस्य द्विवचनरूपं प्रथमपुरुषस्य प्रदध्मतुः। वस्तुतः एतानि रूपाणि अस्माभिः ज्ञातव्यानि। प्रदध्मौ, प्रदध्मतुः, प्रदध्मुः एवं त्रीणि रूपाणि भवन्ति, एकवचने, द्विवचने, बहुवचने अपि। अत्र प्रदध्मतुः इत्येतत् द्विवचने लिट्लकाररूपं भूतकालस्य। अत्र वादितवन्तौ इति अर्थः तत्र। अत्र प्रदध्मतुः अत्र द्विवचनकारणात् कौ प्रदध्मतुः। अत्र पाण्डवः, माधवः, पाण्डवः च। अत्र माधवः पाण्डवश्चैव प्रदध्मतुः। अत्र किं प्रदध्मतुः? अत्र शङ्खौ प्रदध्मतुः। पृथक् पृथक् शङ्खौ आस्ताम्। तौ शङ्खौ प्रदध्मतुः। कीदृशौ तौ? दिव्यौ शङ्खौ। अत्र दिव्यौ नाम अत्र अलौकिकशङ्खौ आस्तां तौ। पुनः अत्र माधवः पाण्डवः च कुत्र भूतवन्तौ इत्युक्ते तत्र स्यन्दने स्थितौ आस्तां। स्यन्दने अतिष्ठतां तौ इति अर्थः। अत्र स्यन्दनं नाम रथः इति। रथे उपविशन्तौ, स्थितौ नाम तत्र स्थितवन्तौ इति अर्थः। तथापि अत्र उपविष्टवन्तौ इत्यपि अर्थः भवति। अतः स्यन्दने उपविष्टवन्तौ तौ माधवः पाण्डवश्चैव दिव्यौ शङ्खौ प्रदध्मतुः इति ज्ञायते। पुनः अत्र स्यन्दनं महत् स्यन्दनं वर्तते तत्। अतः अत्र पुनः विशेषणविशेषभावे तत्र महती स्यन्दने इति भवति। महती स्यन्दने स्थितवन्तौ माधवः पाण्डवश्चैव दिव्यौ शङ्खौ प्रदध्मतुः इति ज्ञेयम्। ततः परं तत् स्यन्दनं कथम् आसीत् इत्युक्ते श्वेतैः हयैः युक्तमासीत् तत् स्यन्दनम्। अत्र श्वेतैः अश्वैः संयुक्तमासीत् तत् स्यन्दनम् इति ज्ञेयम्। अस्तु, एतद् सरलतया अवगम्यते इति मन्ये, अर्थः अवगतः इति मन्ये। पुनः अत्र ततः इत्यनेन पूर्वतनश्लोके स शब्दः तुमुलः भवति इति ज्ञातं। ततः परं पाण्डवपक्षे इमौ द्वौ शङ्खनादं कृत्वा युद्धोत्साहं कुर्वन्ति इति ज्ञेयम्।
माधवः इत्यत्र समासः वर्तते। अत्र वस्तुतः माधवः नाम कृष्णः। तत्र मा नाम लक्ष्मीः। अत्र लक्ष्म्याः धवः नाम पतिः। तत्र लक्ष्म्याः पतिः इत्यस्मिन् अर्थे माधवशब्दः। अतः मायाः धवः माधवः इति षष्ठीतत्पुरुषसमासः। अग्रे पुनः तत्र महती स्यन्दने इत्येतद् उक्तत्वात् तत्र वस्तुतः अर्थद्वयं भवति। विशालमित्यपि एकः अर्थः भवति। अन्यथा तत्र स्यन्दनस्य महत्त्वं बोध्यते इत्यपि उच्यते। अत्र अस्मिन्नेव स्यन्दने गीतोपदेशः अग्रे भविष्यति इत्येतद् तत्र स्यन्दनस्य महत्त्वं वर्तते। अतः तत्रापि तथापि तद् स्यन्दनं महत्त्ववत् वर्तते इत्यपि उच्यते। तथा विशालमपि अस्ति इति केचन। एवं तत्र भेदः दृश्यते। मा इति अत्र प्रातिपदिकं वा? समान मा इति प्रातिपदिकम्। आम्। अत्र सम्पूर्णपदं किं भवति मा उपयुज्य? मा इत्युक्ते लक्ष्मीः इत्येव अर्थः। ओ मा एव प्रथमाविभक्ति एकवचनरूपम्। मा इति प्रथमाविभक्ति लक्ष्मी। मदर् लक्ष्मी इत्येव अर्थः। अस्तु। Thank you for watching this video online. If you have any queries or feedback about this session or series, post them in the comment section below. If you like to join the live course, you can use the link given in the description to register for the course and ensure that you meet the prerequisites of the course. And if you like this video, please like and share this video with others. And dhanyavadaha vayam punaha milishyamah.